జై శ్రీమన్నారాయణ नारायण श्रीमन नारायणयम దశకంలో మొదటి శ్లోకం కళ్యతామ్ मम குருశ్వతావతిం కళ్యతే భవదు పాసనమ్ యయ కళ్యతామ్ मम కళ్యతే భవదు పాసనమ్ पुष्टयासुतव तुष्टिमाप्नुयां स्पष्टमष्टविदयोगचर्यया पुष्टयासुतव तुष्टिमाप्नुयाम् जय श्रीमन्नारायण ब्रह्मचर्य दृढतादिभिर्यमयीः आप्लवाधिनियमैश्च पाविता ब्रह्मचैर्य दृढतादिभिर्यमयीः आप्लवादिनियमयस्य पाविताः कुर्महे दृढममी सुकासनं पङ्कजाद्यमपि वा भवात्परः कुर्महे दृढममी सुकासनं पङ्कजाद्यमपि वा ब्रह्मचर्यदृढतादिभिर्यमैराप्लवाधिनियमैश्च पाविताः कुर्महे दृढममी सुनं पङ्कजाद्यमपि वा भवत्पराः तारमन्तरनुचिन्त्य सन्ततं प्राणवायुमभियम्य निर्मला न्तरनुचिन्त्य सन्ततं प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषया तथा प्रह्रुः उच्यास्महे भवदुपासनोन्मुकाः इन्द्रियाणि विषयादधा प्रहृः उच्यास्महे भवदुपासनोन्मुकाः नुचिन्त्य सन्ततं प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषया तदा प्रहृत्या स्महे भवदुपासनोन्मुखाः अस्फुटेव पुषिते प्रयत्नतो धारयेमधिषणां मुहुर्मुहुः अस्फुटेव पुषिते प्रयत्नतो धारयेमधिषणा मुहुर्मुहुः तेन भक्तिरसमन्तरार्द्रताम् उद्वहेम भवदङ्गृचिन्तका तेन भक्तिरसमन्तरार्द्रताम् उद्वहेम भवदङ्ग्रिचिन्तका विस्फुटावयव भेदसुन्दरं त्वद्वतप्पुः सुचिरशीलनावसात् विस्फुटावयवभेदसुन्दरं त्वद्वपुः सुचिरशीलनावसात् अस्र मम मनसि चिन्तयामहे ध्यानयोगनिरतास्पदाश्रयः मनसि चिन्तयामहे निरतास्त्र ध्यायतां सकलमूर्तिमीदृशीं उन्मिषन् मधुरता हृतात्मनां ध्यायतां सकलमूर्तिमीदृशीं उन्मिषन् मधुरता न्द्रमोदरस्वरूपमान्तरं ब्रह्मरूपमयितेव भासते ध्यायतां सकलमूर्तिमीदृशी उन्मिषन् मधुरता कृतात्मनां सान्द्रमोदरस्वरूपमान्तरं सा ब्रह्मरूपमयितेव भासते तत् स्थितिं त्वत्समाधिमयि विश्वनायक तत्समास्वधनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक आश्रिताः पुनरतः परिच्युता आरभेमहि च धारणादिकम् आश्रिताः पुनरतः परिच्युताव आरमे आरभेमहि च धारणादिकम् तत्समास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक आश्रिताः पुनरतः परिच्युताव् आरभेमहि च धारणादिकम् जय श्रीमन्नारायण जय जय श्रीमन्नारायणः